अथ 2,000 सर्गः। रामस्य वचनम् श्रुत्वा भरतः प्रत्युवाचः किम् मे धर्माद्विहीनस्य राजधर्मः करिष्यति। शाश्वतोऽयम् सदा धर्मस्थितोऽस्मासु नरर्षभ। ज्येष्ठे पुत्रे स्थिते राजा न कनीयान् भवेन्नृपः। स समृद्धाम् मया सार्धमयोध्याम् गच्छ राघव। अभिषेचय चात्मानम् कुलस्यास्य भवायनः। राजानम् मानुषम् प्राहुर्देवत्वे सम्मतो मम। यस्य धर्मार्थसहितम् वृत्तमाहुरमानुषम्। केकयस्थे च मयि तु त्वयि चारण्यमाश्रिते। धीमान् स्वर्गम् गतो राजा यायजूकः सताम् मतः। निष्क्रान्तमात्रे भवति सह सीते स लक्ष्मणे। दुःखशोकाभिभूतस्तु राजा त्रिदिवमभ्यगात्। उत्तिष्ठ पुरुषव्याघ्र क्रियतामुदकम् पितुः। अहम् चायम् च शत्रुघ्नः पूर्वमेव कृतोदकौ। प्रियेण किल दत्तम् हि पितृलोकेषु राघव। अक्षयम् भवतीत्याहुर्भवांश्चैव पितुः प्रियः। त्वामेव शोचंस्तव दर्शनेऽप्सुस्त्वय्येव सक्तामनिवर्त्य बुद्धिम्। त्वया विहीनस्तव शोकरुग्णस्त्वाम् संस्मरन्नेव गतः पिता ते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 2,000 सर्गः।